प्रज्ञा विवर्धन नमः गणेशा नम अज्ञा विवर्धन स्त्रोत्र मंत्र सनत्कुमर ऋषि स्वामी अनुष्टुप छन्दः सकलविद्यासिद्ध्यर्थं जपे विनियोगः श्रीस्कन्द उवाच योगीश्वरो महासेनः कार्तिकेयोगनिनन्दनः स्कन्दकुमारसेनानिः स्वामी शङ्करसम्भवः गाङ्गेयस्ताम्रचूडश्च ब्रह्मचारीशिखिध्वजः तारकारीरुमापुत्रः क्रौञ्चारिश्च षडाननः शब्दब्रह्मसमुद्रश्च सिद्धसारस्वतो गुहः सनत्कुमारो भगवान् भोगमोक्षफलप्रदः शरजन्मागणाधीश पूर्वजो मुक्तिमार्गकृत् सर्वागमप्रणेता च वाञ्छितार्थप्रदर्शनः अष्टाविंशति नामानि मदीयानी तियपठेत् प्रत्यूषं श्रद्धया युक्तो मूको वाचस्पतिर्भव महामंत्रम मम ना कीतनम महाप्रज्ञावा विचारणा श्रीस्कंदपुराणे काहात् प्रज्ञा विवर्धन स्त्रोत्र संपूर्ण